ॐ नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। परम पूज्यानां पदवाक्य प्रमाण पारावारिणानां गोलोकवासिनां विश्वनाथ स्वरूपाणां अस्मद्विद्या गुरूणां चरणारविन्दयोः साष्टांगं प्रणिपत्य अस्माकं सर्वेषां पूज्यानां स्वामी चरणानां चरणारविन्दयोः सश्रद्धं प्रणिपत्य अद्यतनं व्याख्यानं प्रारभ्यते। पूर्वेद्युः वर्णात्कारः इत्यस्य परिष्कृतः अर्थः अस्माभिः अधिगत आसीत्। इदानीं शेखरे विचार्यमाणः विषयः वर्तते यत् चतुर्दश महेश्वर सूत्राणां कृते आम्नाय शब्दस्य प्रयोगः युज्यते न वा। शेखरकार मते चतुर्दश सूत्राणां कृते साम्नाय शब्दस्य आम्नाय शब्दस्य वा आवश्यं प्रयोगः युज्यते इति सप्रमाणम् इह ग्रन्थे निरूपयिष्यते। तत्र शेखरकृद्भिः पूर्वं शंका कृता, ननु चतुर्दश सूत्र्याम् अक्षर समाम्नाय इति व्यवहारानुपपत्तिः आम्नाय साम्नाय शब्दयोः वेदे एव प्रसिद्धेः इत्यतः माहेश्वराणीति। अस्य ग्रन्थस्य अयम् आशयः सिद्धान्त कौमुद्यां श्रीमता भट्टोजी दीक्षितेन चतुर्दश सूत्राणि उपक्रम्य इति माहेश्वराणि सूत्राणि अनादि संज्ञार्थानि इत्युक्तम्। अस्यां पंक्तौ माहेश्वराणि इति पदम् आगतं वर्तते। तर्हि इति सूत्राणि माहेश्वराणि अनादि संज्ञार्थानि इति व्यत्यस्य दीक्षितैः किमर्थं न पंक्ति लिखिता, अथ च माहेश्वर इति पदस्य प्रयोगः किमर्थं कृतः, अस्य प्रश्नस्य तात्पर्यं समाधानं च नागेशभट्टैः उच्यते। यत् चतुर्दश सूत्र्याम् अक्षर समाम्नाय इति शब्दस्य प्रयोगः वर्तते। चतुर्दश सूत्राणां कृते अक्षर समाम्नायस्य प्रयोगः प्रामाणिकैः आचार्यैः क्रियते, किन्तु केषाञ्चित् शंका आसीत् यत्
चतुर्दश सूत्र्याम् अक्षर समाम्नाय इति शब्दस्य प्रयोगः नैव युज्यते यतो हि आमनाय शब्दस्य साम्नाय शब्दस्य वा प्रयोगः वेदस्य कृते एव प्रसिद्धः। इमानि चतुर्दशानि सूत्राणि वेदभूतानि न वर्तन्ते अतः एतेषां कृते साम्नाय शब्दस्य प्रयोगः नैव युज्यते। तस्य समाधानं नागेशभट्टैः क्रियते यत् अस्य प्रश्नस्य समाधानाय एव दीक्षितैः सिद्धान्तकौमुद्यां प्रथमतया माहेश्वराणि इति पदं प्रयुक्तं वर्तते। माहेश्वराणि इत्यस्य अर्थः महेश्वर प्रसादात् लब्धानि। कथं? महेश्वर शब्दात् तत आगत इति सूत्रेण आगत इत्यर्थे अण प्रत्यये कृते माहेश्वरम्, महेश्वरात् आगतम् इति माहेश्वरम् इति पदस्य निष्पत्तिः भवति। तर्हि महेश्वरात् आगतानि अर्थात् भगवतः महेश्वरात् लब्धानि भगवता पाणिनिना इमानि सूत्राणि। तर्हि अस्य सूत्रस्य कर्ता महेश्वरः न वर्तते अपितु अ इ उण इत्यादि वर्णाः श्रुतिरूपाः। श्रुतिरूपाणां क्रमविशिष्टानां वर्णानां लाभः भगवतः महेश्वरस्य प्रसादात् भगवता पाणिनिना प्राप्तः। अतः महेश्वर प्रसादात् इमानि चतुर्दश सूत्राणि लब्धानि वर्तन्ते। एवंच येषाम् आनुपूर्वी श्रुतिरूपा एव अस्ति। अतः श्रुतिरूपाणां क्रमविशिष्ट वर्णानां कृते साम्नाय शब्दस्य प्रयोगः युज्यते एव। अतएव नंदिकेश्वर कृत काशिकायां येनाक्षर समाम्नाय मधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः इत्युक्तम्। येनाक्षर समाम्नायम् अधिगम्य महेश्वरात्, महेश्वरात् येन पाणिनिना अक्षर समाम्नायम् अधिगम्य कृत्स्नं व्याकरण शास्त्रं प्रोक्तं तादृशाय पाणिनये नमः। तर्हि श्रुतिरूपाः क्रमविशिष्टाः वर्णाः भगवता पाणिनिना महेश्वर प्रसादादेव लब्धाः वर्तन्ते। अतः एतेषां क्रमविशिष्टानां वर्णानां श्रुतिरूपत्वम् अस्ति। तत्र च प्रमाणं नागेशभट्टैः उपन्यस्तम्। एकवारम् अहं पङ्क्तिं पठामि। ननु चतुर्दश सूत्र्याम् अक्षर समाम्नाय इति व्यवहारानुपपत्तिः आम्नाय साम्नाय शब्दयोर्भेदे एव प्रसिद्धेरित्यतः माहेश्वराणि इति महेश्वरात् आगतानि इत्यर्थः। महेश्वर प्रसादात् लब्धानि इति फलितम्। एवंच इयम् आनुपूर्विका श्रुति रेवैषा। तत्प्रसादात् पाणिनिना लब्धा। श्रुतिमूलकत्वात् अस्यैव वेदांगत्वम्। श्रुतिमूलकत्वात् इत्युक्ते व्याकरण शास्त्रस्य
मूलं भवति 14 सूत्रम। 14 सूत्रमेव आधारीकृत्य भगवता पाणिनिना व्याकरणशास्त्रं विरचितम्। एवञ्च व्याकरणशास्त्रस्य मूलं भवति 14 सूत्रम्। अधुना 14 सूत्रे अनुबन्धं विहाय अन्ये सर्वेपि क्रमविशिष्टाः वर्णाः श्रुतिरूपाः वर्तन्ते। एवञ्च श्रुतिमूलकत्वं भगवत्पाणिनि विरचित व्याकरणे समागतम्। अतः अस्य पाणिनि विरचित व्याकरणशास्त्रस्य वेदाङ्गत्वं श्रुतिमूलकत्वात् सिद्धं भवति इति तात्पर्यम्। अत्र पंक्तिः वर्तते श्रुतिमूलकत्वात् अस्यैव वेदाङ्गत्वं। तर्हि श्रुतिमूलकत्वात् अस्यैव वेदाङ्गत्वं अस्यां पंक्तौ एवकारः भिन्नक्रमः इति एकं व्याख्यानम्। अस्याः पंक्तेः समन्वयः कथं कार्यम्? केवलं श्रुतिमूलकत्वात् अस्यैव वेदाङ्गत्वम् एवकारः अवधारणार्थकः स्यात् तर्हि पाणिनि व्याकरणस्यैव वेदाङ्गत्वं वर्तते। एवं अर्थस्वीकारे पाणिनि व्याकरणस्य रचनायाः प्राक् वेदस्य 5 एव अंगानि स्युः। वेदस्य षडङ्गत्वं भज्येत। अतः यथा श्रुतार्थः नैव अत्र विवक्षितः, अपितु अस्याः पंक्तेः परंपरायां द्विधा व्याख्यानम् उपलभ्यते। प्रथमं व्याख्यानम् एवकारः भिन्नक्रमः। भिन्नक्रमः इत्यस्य अर्थः श्रुतिमूलकत्वात् अस्यैव, अस्य इति षष्ठ्यन्तानन्तरं श्रुतस्य एवकारस्य वेदाङ्गत्वम् इति शब्दानन्तरं योजना कार्या इति भिन्नक्रमः इत्यस्मिन् पक्षे। एवञ्च वाक्यस्वरूपं भवति श्रुतिमूलकत्वात् अस्य वेदाङ्गत्वमेव। श्रुतिमूलकत्वात् अस्य पाणिनि विरचित व्याकरण शास्त्रस्य वेदाङ्गत्वम् एव अस्ति, अवेदाङ्गत्वं नास्ति इत्यर्थः। द्वितीयं व्याख्यानं वर्तते एवकारः अप्यर्थकः। अस्मिन् पक्षे भिन्नक्रमार्थकः एवकारः नास्ति, अपितु एवकारः अप्यर्थकः। एवञ्च श्रुतिमूलकत्वात् अस्य अपि वेदाङ्गत्वम्। एवकारः यदा अप्यर्थकः भवति तदा यथा अन्याचार्य विरचित व्याकरणस्य वेदाङ्गत्वम् आसीत्, तदवत् पाणिनि विरचित व्याकरण शास्त्रस्यापि वेदाङ्गत्वम् अस्ति। अयमर्थः फलितः भवति। तथा च तैत्तरीय संहितायाम् इंद्र विरचित व्याकरण शास्त्रस्य ऐन्द्र व्याकरणस्य महति प्रशंसा श्रूयते। अतः ऐन्द्र व्याकरणस्यापि पाणिनि व्याकरण रचनायाः प्राक्
वेदांगत्वं सिद्धति। एवंच पाणिनी व्याकरण शास्त्रस्य रचनायाः अनन्तरं अस्य पाणिनीय व्याकरणस्यापि वेदांगत्वं भवति। तर्हि इदं व्याख्यानं यदा एव शब्दः अप्यर्थकः वर्तते तस्मिन् पक्षे ज्ञेयम्। तर्हि श्रुतिमूलकत्वात् अस्यैव वेदांगत्वम्। अत्र प्रमाणं येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तम् इति शिक्षावचनमेव। अधुना इयं शंका जायते यत् अनुबन्धातिरिक्ताः क्रमविशिष्टाः सर्वेऽपि वर्णाः श्रुतिरूपाः वर्तन्ते। तर्हि अनुबन्धानां कर्ता कः इति एकः प्रश्नः। अस्य प्रश्नस्य समाधानं शेखरकारैः वक्ष्यते। अनुबन्धाः महेश्वरकृता एव। तर्हि अनुबन्धाः महेश्वरकृताः वर्तन्ते इति समाधाने जाते पुनः प्रश्नः स्यात् यत् यदि अनुबन्धाः महेश्वरकृताः वर्तन्ते तर्हि भाष्यासङ्गतिः। यतोहि महाभाष्ये लणसूत्र इति व्याख्यानावसरे भगवता पतञ्जलिना शंका कृता यत् वर्णसमाम्नाये सर्वेऽपि वर्णाः सकृदुपदिष्टाः अनुबन्धाः सर्वेऽपि अनुबन्धाः सकृदुपदिष्टाः अयं णकारः द्विरूपात्तः। अ इ उण इत्यत्रापि णकारः वर्तते, लण इत्यत्रापि णकारः वर्तते। तर्हि उभयोः सूत्रयोः णकाररूपानुबन्धस्य सत्त्वात् अण इण घटितसूत्रेषु सन्देहः भवति यत् अण प्रत्याहारः पूर्वणकारनिष्पन्नः ग्राह्यः अथवा परणकारनिष्पन्नः इति सन्देहः भवति। यथा अणुदित् सवर्णस्य च प्रत्ययः अणवप्रगृह्यस्यानुनासिकः इत्यादिषु सूत्रेषु अणप्रत्याहारस्य ग्रहणं वर्तते। तत्र सन्देहः अणप्रत्याहारः पूर्वणकारनिष्पन्नः परणकारनिष्पन्नो वा इति संदेहे जाते भगवता पतंजलिना समाधानमुक्तम् आचार्य प्रवृत्तिर्ज्ञापयति व्याख्यानतो विशेष प्रतिपत्तिर्नहि संदेहादलक्षणम्। तर्हि आचार्यस्य प्रवृत्तिः ज्ञापयति यत् व्याख्यानतः विशेष प्रतिपत्तिः इत्युक्ते अन्यतमाद्यर्थस्य प्रतिपत्तिः कार्या नहि संदेहात् लक्षणम् अलक्षणम् अननुष्ठापकम् इति निश्चेयम्। तर्हि अणुदित् सूत्रे अणप्रत्याहारः व्याख्यानेन परणकारनिष्पन्नः गृह्यते। एतद् अतिरिक्त सूत्रेषु अणप्रत्याहारः पूर्वणकारनिष्पन्न एव गृह्यते इति सिद्धान्तः। तत्र व्याख्यानमेव शरणं भवति। भवन्तः जानन्त्येव अणुदित् सूत्रे अणप्रत्याहारः परणकारनिष्पन्नः इत्यत्र रित् उत् इत्यत्र रित् इत्यत्र तपरकरणमेव प्रमाणं वर्तते। अतः अणुदित् सूत्रे अणप्रत्याहारः परणकारनिष्पन्नः रित् उत्
इति सूत्रे रीति इत्यत्र तपरकरणा अणो प्रगृह्यस्य अनुनासिकः इति सूत्रे अण प्रत्याहारः पूर्वणकार निष्पन्न एव प्रथमोपस्थितत्वात्। तर्हि अधुना आचार्य प्रवृत्ति ज्ञापयति इति भगवता भाष्यकृता उक्तम्। यदि महेश्वर कृता एव अनुबन्धाः वर्तन्ते तर्हि आचार्य शब्देन कस्य ग्रहणम्? भगवतः भाष्यकारस्य तु आचार्य शब्देन पाणिनेराचार्यस्य ग्रहणम् इति तात्पर्यं प्रतिभाति। शेखरकार मते अनुबन्धाः महेश्वर कृताः, तर्हि अधुना लण इत्यत्र यः नकारः स महेश्वर कृतः, तर्हि भाष्यासंगतिः। तस्य समाधानं नागेश भट्टैः उच्यते अनुबन्धाः महेश्वर कृता एव वर्तन्ते, किन्तु आचार्य प्रवृत्तिर्ज्ञापयति इति भाष्यवाक्ये आचार्य पदेन भगवान महेश्वर एव विवक्षितः, भगवान महेश्वर एव ग्राह्यः। एवञ्च उपदेश पदार्थेपि, उपदेश इत्युक्ते आद्युच्चारणं, कस्य आद्युच्चारणं? तर्हि एतत् शास्त्र प्रवर्तकानाम् आद्योच्चारणम्। अधुना एतत् शास्त्र प्रवर्तकाः त्रय एव मुनयः इति तु न, अपितु भगवान् महेश्वरः अपि व्याकरण शास्त्र प्रवर्तकः भवति। एवञ्च भगवद् महेश्वर पाणिनि कात्यायन पतञ्जलीनाम् आद्योच्चारणम् उपदेशः इति तत्रापि आचार्य शब्देन भगवतः महेश्वरस्य ग्रहणं कर्तव्यम्। एवञ अधुना भाष्यासंगतिः नास्ति। तदुक्तं नागेश भट्टैः लणसूत्रेण नकार विषयाचार्य प्रवृत्तिर्ज्ञापयति व्याख्यानत इति इत्यादौ आचार्य पदेन महेश्वरः अनुबन्धाश्च महेश्वर कृता एव इति अनुपदं स्फुटी भविष्यति। इदानीं प्रश्नः, यत् अनुबन्ध वर्ण समाम्नाये ये वर्णाः पठिताः ते श्रुतिरूपाः, अनुबन्धाश्च महेश्वर कृताः इति सिद्धान्तः जातः। तर्हि यमगणनम् इति सूत्रभाष्ये भगवता भाष्यकृता सूत्रघटक मकारस्य प्रत्याख्यानं कृतम्। यमगणनम् इत्यत्र यः मकारः वर्तते तस्य मकारस्य प्रत्याख्यानं कृतम्। कथं? यमगणनम् इत्यत्र मकारः किमर्थम्? तर्हि उच्यते मकार रूपानुबन्धेन जायमानानां प्रत्याहाराणां सिद्ध्यर्थम्। तदुपरि भाष्यकृता उक्तं यमगणनं सूत्रघटक मकार रूपानुबन्धेन ये प्रत्याहाराः जायन्ते ते सर्वेपि प्रत्याहाराः झभय सूत्रघटक ञकारेणैव भवन्तु। झभय सूत्रघटक ञकारेण प्रत्याहारे साधिते ये दोषाः आसन् तेषां सर्वेषां दोषाणां परिहारः भगवता भाष्यकृता कृतः। एवञ्च यमगणनम् इति सूत्रघटकस्य मकारस्य प्रत्याख्यानं भगवता भाष्यकृता कृतम्। यदि अयं मकारः महेश्वर कृतः वर्तते तर्हि महेश्वर कृतस्य अनुबन्धस्य प्रत्याख्यानं यदि भगवता भाष्यकृता क्रियते तर्हि आचार्यस्य महेश्वरस्य
अवहेलना निन्दायाः प्रतीतिः भवति। तस्य समाधानं नागेशभट्टैः उच्यते यत्र भगवता भाष्यकृता सूत्रघटकस्य कस्यचित् पदस्य कस्यचित् वर्णस्य वा प्रत्याख्यानं कृतं तस्य तात्पर्यम् अवगन्तव्यं। प्रत्याख्यानस्य तात्पर्यं किमस्ति? तर्हि उच्यते प्रयोजनं द्विविधं, दृष्टप्रयोजनं दृष्टादृष्टप्रयोजनम् इति द्विविधं प्रयोजनम्। एकं दृष्टप्रयोजनं भवति, अपरं दृष्टादृष्टप्रयोजनं भवति। यथा अस्माभिः भोजनं क्रियते, भोजनस्य दृष्टं प्रयोजनं वर्तते क्षुन्निवृत्तिः। तर्हि दृष्टप्रयोजनकं भोजनं वर्तते। यागादिः क्रियते, दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत। तर्हि दर्शपूर्णमासेष्टिः क्रियते, तस्याः इष्टेः अदृष्टप्रयोजनं वर्तते। लोके तस्य प्रयोजनम् अस्माभिः अनुभवितुं न शक्यते, किन्तु दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति श्रुतिवाक्ये स्वर्गपदस्य फलबोधकस्य शब्दस्य उपादानात् दर्शपूर्णमासेष्टेः स्वर्गरूपम् अदृष्टं प्रयोजनम् अस्ति। तर्हि अदृष्टप्रयोजनम् अस्य दर्शपूर्णमासयागस्य वर्तते। तर्हि अस्माभिः किमवगतं? कस्यचित् दृष्टप्रयोजनं भवति, कस्यचित् अदृष्टप्रयोजनं भवति। तर्हि यत्र भगवता भाष्यकृता प्रत्याख्यानं कृतं तस्य प्रत्याख्यानस्य तात्पर्यं वर्तते अस्य पदस्य दृष्टं प्रयोजनं नास्ति। तर्हि प्रत्याख्यानेन दृष्टप्रयोजनस्यैव व्यावृत्तिः भवति, अदृष्टप्रयोजनं तु अस्त्येव। अदृष्टप्रयोजनस्य निवृत्तिः न भवति। तर्हि व्याकरणशास्त्रस्य दृष्टं प्रयोजनं किं? तर्हि दृष्टप्रयोजनं वर्तते शब्दानां साधुत्वप्रतिपत्तिः। तर्हि यत्र प्रत्याख्यानं वर्तते, यथा धातु लोप आर्धधातुके स्वं रूपं शब्दस्य शब्दसंज्ञा इत्यादि शास्त्राणां प्रत्याख्यानम् अस्ति, तस्य शास्त्रस्य दृष्टम् अर्थात् शब्दानां साधुत्व प्रतिपत्ति रूपं प्रयोजनं नास्ति इत्येव प्रत्याख्यानस्य तात्पर्यं। तस्य शास्त्रस्य अदृष्ट प्रयोजनं तु वर्तते एव। स्वं रूपं शब्दस्य शब्द संज्ञा न धातु लोप आर्ध धातुके इत्यादि शास्त्राणां पारायणेन अदृष्ट रूपं प्रयोजनं तु सिद्धत्येव। अंगानां पारायणेन अदृष्ट रूप प्रयोजनस्य शास्त्रे प्रतिपादितत्वात्। अंगानां पारायणं क्रियते, तर्हि पारायणेन अदृष्ट रूपं प्रयोजनं जायते एव। यस्य शास्त्रस्य दृष्ट रूपमपि प्रयोजनं संभवति, तर्हि दृष्ट रूपस्यापि प्रयोजनस्य सिद्धिः भवति, अदृष्ट रूपस्य प्रयोजनस्यापि सिद्धिः भवति। यथा इको यणचीति शास्त्रम्, आद्गुणः इति शास्त्रम्। अस्य शास्त्रस्य पारायणेन उभयविधस्य दृष्टरूपस्य प्रयोजनस्य, दृष्टरूप प्रयोजनम् इत्युक्ते शब्दानां साधुत्व प्रतिपत्ति रूपस्य प्रयोजनस्य अदृष्टरूपस्य प्रयोजनस्य च अवाप्तिः भवति। तर्हि यत्र भगवता भाष्यकृता
प्रत्याख्यानं कृतं तत्र सर्वत्रापि तस्य वर्णस्य पदस्य वा दृष्टरूपं प्रयोजनं नास्ति इत्येवम् अर्थपरमेव प्रत्याख्यानं वर्तते। सर्वथा प्रयोजनराहित्य प्रतिपादकं प्रत्याख्यानं भगवतः भाष्यकारस्य न वर्तते। अतः यमगणनम् इति सूत्रे मकार रूपानुबंध प्रत्याख्यानेपि भगवतः महेश्वरस्य अवहेलना निंदा वा नावगम्यते। यतो हि मकार रूपानुबंध पारायणेन अदृष्ट रूपस्य प्रयोजनस्य सिद्धिस्तु आवश्यमेव भविष्यति। तर्हि शेखरकृतिः अत्र उच्यते यमगणनम् इत्यत्र मकार प्रत्याख्यान परभाष्यन्तु किम् अदृष्टार्थमेव तदुच्चारणम् उत दृष्टार्थमपि इत्येवं विचारपरम्। तत्र भगवता भाष्यकारेण मकारस्य प्रत्याख्यानं कृतं। तस्य प्रत्याख्यानस्य किं तात्पर्यं यत् मकारोच्चारणस्य दृष्टं प्रयोजनमस्ति अथवा अदृष्ट प्रयोजनमस्ति इति संशयं कृत्वा दृष्ट प्रयोजनं न संभवति। अतः अदृष्ट प्रयोजनकमेव मकारोच्चारणम् इत्येव प्रत्याख्यान तात्पर्यं वर्तते भगवतः भाष्यकारस्य। एवमेव सर्वत्र प्रत्याख्यानम् एवं परमेव। अतः यत्र कुत्रापि प्रत्याख्यानं भगवता भाष्यकृता कृतं वर्तते तदुक्तं स्वं रूपं शब्दस्य शब्दसंज्ञा न धातुलोप आर्धधातुके इत्यादिषु स्थलेषु तत्र सर्वत्रापि अस्य शास्त्रस्य दृष्टं प्रयोजनं नास्ति अदृष्टं प्रयोजनं तु अस्त्येव इत्येवं परमेव भगवतः भाष्यकारस्य प्रत्याख्यानं वर्तते। अन्यथा यदि उभयविध प्रयोजन राहित्य परं प्रत्याख्यानं स्यात् तर्हि अंगानां पारायणे धर्मश्रवणेन तत्र तत्र पाणिनि न्यास प्रत्याख्यानस्यापि असंगति स्यात्। यदि उभयविध प्रयोजन राहित्यं प्रत्याख्यानेन प्रतिपादितं स्यात् तर्हि अंगानां पारायणेन श्रवणेन वा धर्मस्य अवाप्तिः भवति। किन्तु यत्र भगवता पाणिनिना न्यासः कृतः पाणिनिना यत् पदं प्रयुक्तं तत्पदम् अपसार्य पदान्तरस्य निवेशः भगवता भाष्यकृता कृतः अथवा तत्पदं प्रत्याख्यातं तत्सूत्रं प्रत्याख्यातं तर्हि अधुना तस्य पारायणेन तत्रापि अंगत्वम् अस्त्येव वेदांगत्वं तत्रापि अस्ति किन्तु तस्य पारायणेन धर्मस्य अवाप्तिः न स्यात् इति कृत्वा सिद्धान्त विरोधः। अतः प्रत्याख्यानस्य इदं तात्पर्यम् अवगन्तव्यं यत् तस्य दृष्ट प्रयोजनं नास्ति अदृष्ट प्रयोजनं तु वर्तते एव। अन्यथा अंगानामपि पारायणे धर्मश्रवणेन तत्र तत्र पाणिनिन्यास प्रत्याख्यानस्यापि असंगति स्यात्। तदुक्तम् इको यणचीति सूत्रे सामर्थ्ययोगान् नहि किंचित् अत्र पश्यामि शास्त्रे यदनर्थकं स्यात्। इको यणचीति सूत्र भाष्ये भगवता भाष्यकारस्य अत्र तात्पर्यमस्ति इत्यत्र किं विनिगमकं किं प्रमाणं तर्हि नागेशभट्टैः उच्यते तत्र इको यणचीति सूत्रस्थं भाष्यमेव प्रमाणं। यतो हि तत्र भगवता भाष्यकृता उक्तं सामर्थ्ययोगान् नहि किंचित् अत्र पश्यामि शास्त्रे यदनर्थकं स्यात्। सामर्थ्य योगान
सम्यक् अर्थः प्रयोजनम् इति समर्थः। समर्थस्य भावः सामर्थ्यं। गुणवचन ब्राह्मणादिभ्यो स्ये इति सूत्रेण स्ये प्रत्ययः। सामर्थ्यस्य योगः सामर्थ्य योगः, तस्मात् सामर्थ्य योगः इत्युक्ते योगः इत्युक्ते सम्बन्धः। अधुना सम्यक् अर्थः प्रयोजनं समर्थः, तर्हि समर्थ शब्दस्य अर्थः सम्यक् प्रयोजनं। तस्य भावः सामर्थ्यं, तस्य योगः सामर्थ्य योगः, तस्मात् सामर्थ्य योगः। अस्य शब्दस्य अर्थः जातः सम्यक् प्रयोजन संबंधात्। सम्यक् प्रयोजन संबंधात् यह पाणिनीय शास्त्रे किमपि अनर्थकं प्रयोजन रहितं न पश्यामि इति इको यणचि इति सूत्र भाष्ये भगवता भाष्यकृता उक्तम्। तर्हि अधुना पश्यन्तु, इको यणचि इति सूत्र भाष्ये भगवता भाष्यकृता उच्यते यत् इह पाणिनीय व्याकरणे सम्यक् प्रयोजन संबंधात् किमपि पदं सूत्रं वा अनर्थकं न पश्यामि इति भगवता भाष्यकृता तात्पर्यं प्रतिपादितम्। यदि प्रत्याख्यान स्थले प्रयोजन राहित्यं स्यात् तर्हि स्ववचनेनैव भाष्यकारस्य विरोधस्य स्ववचनमेव विरुध्येत। अतः प्रत्याख्यान स्थलेपि दृष्ट प्रयोजनाभाव एव अस्य पद प्रत्याख्यात सूत्रस्य प्रत्याख्यात पदस्य वा वर्तते इति स्वीकार्यम्। तथा सति दृष्ट प्रयोजना भावेपि तस्य पदस्य शास्त्रस्य वा आनर्थक्यं न भवति। अर्थ इत्युक्ते प्रयोजनं, प्रयोजनं द्विविधं, दृष्ट प्रयोजनम् अदृष्ट प्रयोजनं। तर्हि एकमपि प्रयोजनं सिद्ध्यति चेत् तस्य निष्प्रयोजनकत्वं वक्तुं न शक्यते। प्रयोजनं द्विविधम् अस्ति। यथा दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यादौ स्वर्गरूपम् अदृष्टं प्रयोजनमस्ति। तर्हि दर्शपूर्णमास यागस्य आनर्थक्यं वक्तुं शक्यते? नैव शक्यते। तस्य दृष्टप्रयोजनं नास्ति, तथापि अदृष्टप्रयोजनं स्वर्गरूपं तु वर्तते एव। अतः तस्य अर्थवत्वम् इत्युक्ते सप्रयोजनकत्वं भवत्येव। तर्हि प्रत्याख्यानस्थलेपि अदृष्ट प्रयोजनं तु वर्तते एव। अतः इह पाणिनीय शास्त्रे किमपि अनर्थकं न पश्यामि इत्यभिप्रायकं भाष्यकारस्य वचनम् अत्र प्रमाणं वर्तते यत् प्रत्याख्यात शास्त्रस्य प्रत्याख्यात वर्णस्य प्रत्याख्यात शब्दस्य वा पदस्य वा अदृष्ट प्रयोजनं तु अस्त्येव। तथा च अंगानां पारायणेन श्रवणेन वा धर्मावाप्तिर्भवति इति सिद्धान्तेन सह विरोधोऽपि नास्ति। यत्र शेखरकृद्भिः उक्तं तदुक्तम् इको यणचीति सूत्रे सामर्थ्य योगान् नहि किंचिदत्र पश्यामि शास्त्रे यदनर्थकं स्यात्। किंचित् दृष्टादृष्टार्थवत् किंचित् क्षुद्धादृष्टार्थवत्। अर्थात् तादृशं शास्त्रं यः पाणिनीय व्याकरणे वर्तते यस्य दृष्टादृष्टार्थ प्रयोजनमस्ति, कस्यचित् शास्त्रस्य शुद्धादृष्टार्थ प्रयोजनं वर्तते। तर्हि यस्य प्रत्याख्यानं नास्ति तस्य दृष्टादृष्टार्थ प्रयोजनं वर्तते। यस्य प्रत्याख्यानं जातं तस्य शुद्धादृष्टार्थ प्रयोजनमस्ति। अतः पारायणेन शुद्धादृष्टार्थस्य प्रयोजनस्य सिद्धिस्तु भवत्येव। सर्वथा अनर्थकं न किंचित् इति तदर्थः। तदर्थ इत्युक्ते इको यणचि इति सूत्रे भाष्ये उक्तस्य वचनस्य अर्थः। इको यणचि इति सूत्रे भाष्ये भगवता भाष्यकृता यदुक्तं
सामर्थ्ययोगान् नहि किञ्चित् अत्र पश्यामि शास्त्रे अनर्थकं तस्य शास्त्रस्य तस्य वचनस्य अर्थः नागेशभट्टैः प्रतिपाद्यते यत् भाष्यवचनस्य अर्थः वर्तते किञ्चित् दृष्टादृष्टार्थवत् किञ्चित् शुद्धादृष्टार्थवत् सर्वथा अनर्थकं न किञ्चित् इति तदर्थः तस्य भाष्यवचनस्य अर्थः। किञ्च वृद्धिरादैच इति सूत्रस्थे भाष्येपि भगवता भाष्यकृता उक्तं वर्णेनापि अनर्थकेन न भवितव्यमिति। इह पाणिनीय शास्त्रे एकेनापि वर्णेन अनर्थकेन न भवितव्यं किं पुनः यथा शास्त्रेण अत्र व्याकरण शास्त्रे एकमपि वर्णम् अनर्थकं न वर्तते तर्हि वर्णसंघात रूपं सूत्रं पदं वा कथम् अनर्थकं भवितुमर्हति। यदि यत्र वर्णः अपि अनर्थकः नास्ति यत्र शास्त्रे तत्र शास्त्रे वर्णसंघात रूपं पदं पदसंघात रूपं सूत्रं वा कथम् अनर्थकं भवितुम् अर्हति। अतः एकस्यापि वर्णस्य अनर्थक्यं न वर्तते केवलं कस्यचित् दृष्टादृष्टार्थवत्वम् अस्ति कस्यचित् शुद्धादृष्टार्थवत्वं वर्तते एतावान् एव भेदः सर्वथा अर्थराहित्यं प्रयोजनराहित्यं न वर्तते। तदुक्तमत्र शेखरकारैः वृद्धिसूत्रस्थे वर्णेनापि अनर्थकेन न भवितव्यं भाष्यग्रन्थे अनर्थकत्वं बोध्यार्थराहित्यरूपम् इति न निष्प्रयोजनत्वरूपानर्थक्येन तत्र तत्र प्रत्याख्यानपर भाष्या संगतिः। तर्हि इह शास्त्रे न वर्णेन अपि अनर्थकेन भवितव्यम् इत्यत्र अनर्थक्यं किं रूपं तर्हि बोध्यार्थराहित्य रूपम् अनर्थक्यं भाष्यकारस्य अभिप्रेतं निष्प्रयोजनत्वरूपानर्थक्यं भाष्यकारस्य तु अभिप्रेतं न वर्तते। अतः यत्र यत्र भाष्यकारैः प्रत्याख्यानं कृतं तत्र सर्वत्रापि बोध्यार्थराहित्य रूपमेव अनर्थक्यं पदस्य शास्त्रस्य वर्णस्य वा वर्तते निष्प्रयोजनत्वरूपम् अनर्थक्यं वर्णस्य पदस्य वा नास्ति। अतः तत्तत् सूत्र प्रत्याख्याने तत्तत् वर्ण प्रत्याख्यानेपि भाष्यासंगतिः नास्ति। अतएव सोऽयम् अक्षर समाम्नायः पुष्पितः फलितः चंद्रतारकावत् प्रतिमंडितो ब्रह्मराशीति भाष्यम् उपादाय उक्तं भर्तृहरिणा। यथैवेदम् अविच्छिन्नं चंद्रतारकादि एवं अस्य अक्षर समाम्नायस्य न कश्चित् आधुनिकः कर्ता अस्ति एवमेव वेदपारायणेन स्मर्यमाण इति। अस्याः पंक्तेः आशयः अतएव इत्युक्ते अ इ उण इत्यादीनां श्रुतिरूपत्वादेव अ इ उण इत्यादि वर्णाः श्रुतिरूपाः वर्तन्ते इति स्वीकारादेव सोऽयम् अक्षर समाम्नायः पुष्पितः फलितः चंद्र तारकवत् प्रतिमंडितो ब्रह्मराशि इति भाष्ये उक्तम्। भाष्यस्य टीका भर्तृहरिणा कृता वर्तते।
भाष्य दीपिका इति तस्याः टीकायाः नाम। भर्तृहरिणा महाभाष्यस्य टीका कृता वर्तते, भाष्य दीपिका इति तस्याः टीकायाः नाम। मन्येऽहं महाभाष्यस्योपरि सर्वप्रथमा टीका वर्तते भाष्य दीपिका इति। तर्हि सोऽयम् अक्षरसमाम्नायः पुष्पितः फलितः चन्द्रतारकवत् प्रतिमण्डितो ब्रह्मराशिः, प्रतिमण्डितः इत्यस्य अर्थः सुशोभितः ब्रह्मराशि इति भाष्यम् उपादाय उक्तं भर्तृहरिणा। यथैवेदम् अविच्छिन्नं चन्द्रतारकादि, यथा चन्द्रस्य तारागणस्य वा कश्चन कर्ता न स्मर्यते, चन्द्रः केन कृतः, तारागणः केन कृतः, स चन्द्रः आकाशे सुशोभितो भवति, तारागणः आकाशे सुशोभितो भवति। एवं एव अस्य अक्षर समाम्नायस्य न कश्चित् आधुनिकः, आधुनिकः इत्युक्ते शरीरी, स्मादृशः मादृशः शरीरधारी कर्ता अस्ति। यथा चन्द्रस्य तारागणस्य वा कश्चन कर्ता न स्मर्यते, सूर्यस्य कश्चन कर्ता न स्मर्यते, सूर्यः केन कृतः, चन्द्रः केन कृतः, तारागणः केन कृतः इति कर्ता न स्मर्यते। तद्वदेव अस्य अक्षर समाम्नायस्यापि आधुनिकः देहधारी कर्ता न स्मर्यते। अधुना आधुनिकः देहधारी कर्ता न स्मर्यते इति किमर्थम् उच्यते? तर्हि उच्यते योगशास्त्रे ईश्वरः स्वीकृतः वर्तते। स ईश्वरः कीदृशः? तर्हि विलक्षण एव पुरुषः, स्मादृशः स देहधारी नास्ति। तर्हि अनुबन्धः महेश्वरकृतः, तर्हि महेश्वरः स्मादृशः आधुनिकः देहधारी नास्ति। अतः अनुबन्धानां तत्कृतत्वेपि तत्र भाष्यासंगतिः नास्ति, अथवा अनुबन्धानां शरीरधारी कर्तृत्वं वक्तुं न शक्यते। अतएव आधुनिक इति शब्दस्य प्रयोगः। यथा वेदस्य कश्चन आधुनिकः कर्ता नास्ति, वेदः वेद विषये वेदाः नित्याः इति वैयाकरणानां मीमांसकानां च सिद्धान्तः, वेदः अनित्यः इति नैयायिकानां वेदान्तीनां च सिद्धान्तः। तर्हि येषान्नये वेदस्य अनित्यत्वं वर्तते, तेषान्नयेपि वेदः मादृशैः पुरुषैः कृतः इति तु न, अपितु विलक्षण पुरुषैः ईश्वरैः वेदः कृतः वर्तते। वेदस्य अनित्यत्व पक्षेपि आधुनिकः शरीरधारी कश्चन कर्ता नोपलभ्यते। अतएव यस्य निःश्वसितं वेदाः, यस्य नारायणस्य श्वासभूताः वेदाः वर्तन्ते इति पुराणे प्रतिपादितेपि नारायणः देहधारी कर्ता नास्ति। वयं देहधारिणः वर्तामहे, तर्हि अस्माकं ज्ञानम्, अस्माकं इच्छा, अस्माकं कृतिः अनित्या वर्तते। किन्तु भगवतः नारायणस्य ज्ञानं नित्यम्, इच्छा नित्या, कृतिः नित्या, स सर्वज्ञः, स सर्वशक्तिमान्, कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः स नारायणः। अतः मादृशेभ्यः पुरुषेभ्यः स विलक्षणः नारायणः भवति। तर्हि
वेदस्य नारायण श्वासभूतत्वेपि तस्य आधुनिक कर्तृत्वं न सिद्धं भवति। अनित्यत्व पक्षे एवं व्याख्यानम्। नित्यत्व पक्षे तु वेदानां नित्यत्व पक्षे तु तस्य कर्ता एव न स्मर्यते। अतः यथा वेदाः अपौरुषेयाः नित्याः वर्तन्ते तद्वत् अयम् अक्षरसमाम्नायोऽपि अपौरुषेयः नित्यः। वेदानां पौरुषेयत्व पक्षे तु अस्य यथा वेदस्य आधुनिकः शरीरधारी कश्चन कर्ता नोपलभ्यते तदवदेव अस्य अक्षरसमाम्नायस्य आधुनिकः शरीरधारी कश्चन कर्ता नोपलभ्यते इति अर्थः ज्ञेयः। आधुनिकः शरीरी पुष्पितत्वं तन्मूलक शब्द शास्त्र द्वारेण शब्द प्रयोगेन च फलितत्वम्। महाभाष्य वाक्ये स्वयं अक्षर समाम्नायः पुष्पितः, तर्हि पुष्पित शब्दस्य का अर्थः? तर्हि उच्यते पुष्पितत्वं तन्मूलक शब्द शास्त्र द्वारेण शब्द प्रयोगेन च फलितत्वम्। तन्मूलक इत्युक्ते श्रुति मूलक, शब्द शास्त्र द्वारेण शब्द प्रयोगेन च फलितत्वम्। यथा एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुग्भवति इति अस्ति। यदि शब्दशास्त्रेण शब्दस्य प्रक्रियां ज्ञात्वा तस्य प्रयोगः क्रियते तर्हि स्वर्गे लोके च कामधुग्भवति। अतः श्रुतिमूलकत्वेन शब्दशास्त्र द्वारा शब्द प्रयोगेन च अक्षर समाम्नायस्य फलितत्वं पुष्पितत्वं वा ज्ञेयम्। उक्तञ्च चतुर्दश सूत्र व्याख्यायां नन्दिकेश्वर कृतकासिकायां नृत्तावसाने नटराजराजो ननादठक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धानेतद्विमर्शे शिवसूत्रजालम्। अत्र सर्वत्र सूत्रेषु अन्त्यं वर्ण चतुर्दशं धात्वर्थं समुपादिष्टं पाणिन्यादिष्ट सिद्धये इति। अस्य व्याख्यानं श्वः करिष्यते। कालः जातः, छात्राणाम् अन्यत्रापि कक्षा भवति इति राहुल महोदयैः अहं सूचितः। अतः अत्रैव विरमामि। नत्वा फणीशं नागेशस्तनुते अर्थप्रकाशकं मनोरमो मार्धदेहं लघुशब्देन्दुशेखरं। श्रीगुरुभ्यो नमः। छात्राणां कश्चन प्रश्नः अस्ति चेत् वदन्तु। महोदय, एकमेव पृच्छामि। एतद् विमर्शे शिवसूत्रजालं विमर्शपदस्य कथं व्याख्यानं भवति? तदेव अधुना व्याख्यानं न कृतं, श्वः करिष्यते इत्युक्तं खलु। अस्तु अस्तु महोदय, तत्र कस्मात् धातोः निष्पन्नम् इत्यादिकम् अस्तु, तर्हि श्वः भविष्यति। तदेव अतएव अधुना कारिकाद्वयस्य व्याख्यानं न कृतं खलु। अस्तु महोदय, अस्तु। श्वः वक्ष्यते। अन्यः नास्ति प्रश्नः? अस्तु, अत्र समापयामि। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमामि।